व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटिरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतवृषदैरंशुः प्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति पटले संबद्धाः समेपि विद्वांसः समेपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति पटलस्य संस्थापकः राजकुमारः। साम्प्रतम् आचार्य राम मनोहर मिश्र महाभागानां विषये स्मृति व्याख्यानमाला या योजिता वर्तते। काश्याः शास्त्र परंपरा इति प्रकल्पे तत्र भूति टीकायाः पदार्थ विमर्शः इति विषयः विचाराय समास्थितः। तस्मिन् आलोके अकृत विवाह पाणिनीयाः इति परिभाषा विषये यथामति अयं जनः स्वविचारान् प्रकटयिष्यति। आचार्य राम मनोहर मिश्रः अतीव आचार्य भक्ताः आसन्। तेषां गुरवः आचार्य पुरुषोत्तम त्रिपाठी महाभागाः ते च महाशयजी महोदयानां साक्षात् शिष्याः आसन्। तस्यामेव परंपरायाम् अस्माकं गुरवः स्वर्गीय आचार्याः रामबदन शुक्ल महाभागाः तेपि महाशयजी महोदयानां साक्षात् शिष्याः आसन्। येभ्यः अयं जनः भूतिटीका सहितं परिभाषेन्दुशेखरम् अन्याञ्च ग्रन्थान् व्याकरणशास्त्रस्य न्यायशास्त्रस्य च पठितवान्। तद्दृष्ट्या अस्माकं या आचार्य परंपरा आचार्य मिश्राणां च या परंपरा सा एकैव विद्यते। आचार्यान् प्रति तेषां निष्ठा अति प्रबला आसीत्। आचार्याः राम मनोहर मिश्राः अतीव शिष्यवत्सलाः। शिष्यान् प्रति तेषाम् अत्यधिकं तत्र प्रेम आसीत्। ते सर्वदैव तानि स्नेह्यन्ते स्म। तेषां यत् किमपि कार्यम् अध्ययनादिकं वा अन्यद् या किमपि कार्यं तत् सर्वं ते कुर्वन्ति स्म, कारयन्ति स्म च। अतएव सर्वदैव शिष्येषु ते प्रतिष्ठिताः आसन्। अतीव ते गुणग्राहिणः अपि आसन्। कश्चन किमपि नूतनं ब्रूते चेत् तस्य समीपं स्वयमेव गत्वा तस्य विषयस्य विषये तेषाम् अतीव महनीया जिज्ञासा भवति स्म। एवं भूतेभ्यः आचार्य मिश्रपादेभ्यः तत्र शुभकामनाः अनन्ताः अयं जनः समर्पयति। परिभाषेन्दुशेखर ग्रन्थः महामहोपाध्याय नागेश भट्ट विरचितः अतीव गूढ़ग्रन्थः वर्तते। यद्यपि तत्र अनेकाः टीकाः विद्यन्ते तासु टीकासु रामकृष्णशास्त्री येषाम् अपरं नाम ताताचार्य इति आसीत् ते एतस्य ग्रन्थस्य उपरि तत्र भूति नाम्नीं टीकां कृतवन्तः। तात्याशास्त्री इति तेषाम् अपरं नाम आसीत्। सा टीका यथा तत्र नागेश भट्ट अभिप्रायं प्रकाशयन्ति
तथैव किमपि नूतनमपि ते कथयन्ति। एवं नास्ति केवलं तत्र ग्रन्थविचारः एव तेषां कृते आवश्यकः वर्तते, अपि तु यत् किमपि नूतनं वक्तव्यं वर्तते तदपि ते कथयन्ति। आधुनिकदृष्ट्या भूतिटीका तत्र शोधस्वरूपा वर्तते, यतो अनेके नूतनाः विचाराः तत्र प्रकटिताः सन्ति। एवं भूतः अयं ग्रन्थः। तत्र आकृतिविवाहः पाणिनीय इति परिभाषा अपि विचारिता वर्तते, तस्मिन् विषये किञ्चित् वदिष्यामि। एतत् पाणिनीयं शास्त्रं यद्वर्तते तत् प्रायः सर्वे जानन्त्येव, यत् सर्वस्य उपकारकं वर्तते। पाणिनीयं महाशास्त्रं सर्वशास्त्रोपकारकम् इति तत्र भणितिः सर्वत्र राजते एव। एषा विभणितिः सर्वत्र विद्यते, कारणं पाणिनीयं च सर्वशास्त्रोपकारकम्। व्याकरणशास्त्रमपि यथा वेदाः अनादयः सन्ति, नित्याः सन्ति, तदङ्गत्वात् व्याकरणादीनि यानि अङ्गानि सन्ति तान्यपि नित्यानि इति वक्तुं शक्यते, यतो हि श्रुतिपरम्परायां तादृशी एव स्थितिः वर्तते। एतत् वन्यत् यत् ग्रन्थाः तत्र भिन्नाः भिन्नाः भवन्ति। यथा साम्प्रतं पाणिनेः ग्रन्थः वर्तते, पूर्वं कस्यचित् अन्यः ग्रन्थः आसीत्, किन्तु सर्वेषु ग्रन्थेषु या विचारपरम्परा वर्तते सा तुल्यैव वर्तते इति कृत्वा ते विचाराः अनादयः वर्तन्ते इति वक्तुं शक्यते। व्याकरणशास्त्रस्य मुख्यं प्रयोजनं यथा भगवता भाष्यकारेण प्रतिपादितं शब्दानाम् अनुशासनं। तस्य प्रतिपत्तये एव पाणिनिना सूत्राणि विहितानि, कात्यायन वरुरुचिना वार्तिकानि विहितानि, महाभाष्यकार पतञ्जलिना च महाभाष्यवचनानि विरचितानि, तेषां तादृशी व्याख्या विहिता वर्तते। तत्रैव प्रक्रियोपकारिकाश्च सन्ति परिभाषाः। परिभाषा नाम कः पदार्थः इति जिज्ञासायाम् अनेके विचारकाः स्वमतानुसारेण परिभाषालक्षणं प्रतिपादितवन्तः। यथा हरदत्तः पदमञ्जर्यां परिभाषालक्षणं प्रतिपादयति, परितः सर्वत्र पूर्वत्र परत्र व्यवहिते अनन्तरे च भाष्यते कार्यम् अनया सा परिभाषा इति परिभाषालक्षणं विदधाति। कश्चन प्राचीनो विद्वान् तत्र परितो व्यापृतां भाषां परिभाषां प्रचक्षते इत्येवं परिभाषायाः लक्षणं विदधाति। तथैव कश्चिच्च विधौ नियमकारिणी परिभाषा, अनियमे नियमकारिणीत्वं परिभाषात्वम् एवं रूपेण प्रतिपादितम्। तत्रैव परिभाषेन्दुशेखरस्य दुर्गाटीकाकारः आचार्याः हर्षनाथमिश्रमहाभागाः लिंगवत्वे सति फलवत्वं परिभाषात्वम् एवं रूपेण एकत्र लक्षणं कृतवन्तः। अनन्तरं च तस्मिन् लक्षणे विचार्य किमपि अन्यत् लक्षणमपि ते प्रदर्शयन्ति। विधिशास्त्र प्रवृत्ति निवृत्त्युपयोगी साधुत्वाप्रकारक शक्य विषयक बोधजनकत्वे सति अधिकारभिन्नत्वं परिभाषात्वम् इत्यपि लक्षणं तैः विहितम्। तात्याचार्यः सर्वत्र किमपि विलक्षणम् अतीव सुस्पष्टं च ब्रूते। अतएव स भूतिटीकायां परिभाषायाः लक्षणम् अतीव शोभनम् उपन्यस्तवान्। संकेतग्राहक भिन्नत्वे सति शब्दधर्मिक साधुत्व प्रकारक शास्त्रजन्या प्रामाण्य ज्ञानानास्कन्दित बोधे सहकारित्वेन
मुन्यभिप्रियतत्वे सति पाणिनिच्चरित भिन्नत्वम् इति। यद्यपि एतत् परिभाषा लक्षणं केवलं व्याख्यानतो विशेष प्रतिपत्ति इत्यादिषु परिभाषास्वेव गच्छति, सामान्यं परिभाषा लक्षणम् एतन्न वर्तते। तेन तस्मिन्निति निर्दिष्टे पूर्वस्य इत्यादिषु परिभाषासूत्रेषु एतस्य स्वरूपम् एतस्य लक्षणम् एतल्लक्षणं तत्र न संगच्छते। कथं पाणिनिच्चरित भिन्नत्वम् इत्यंशस्य तत्र स्यात् चेद अयम् अंशः तत्र त्यज्यते। सामान्यं यत् लक्षणं परिभाषायाः तत् कथं भवितुमर्हति, तल्लक्षणम् अनेन जनेन किञ्चित् संशोधितं वर्तते। संकेतग्राहक भिन्नत्वे सति शब्दधर्मिक साधुत्व प्रकारक शास्त्रजन्या प्रामाण्य ज्ञानानस्कन्दित बोध सहकारित्वेन मुन्यभिप्रेतत्वे सति विधिसूत्रैक वाक्यतया लक्ष्य संस्कारक बोधजनकत्वम् एवं रूपेण एतल्लक्षणं भवितुमर्हति। यद्यपि एतल्लक्षणं सर्वथा भूतिकार सम्मतं भूतिकारस्यैव वर्तते, पाणिनिच्चरित भिन्नत्वम् इत्यस्य स्थाने विधिसूत्रैक वाक्यतया लक्ष्य संस्कारक बोधजनकत्वम् इत्येव तत्र संपूरितं। यतोहि एतल्लक्षणम् अन्येषु परिभाषा लक्षणेषु तथा वर्तते। एवं अत्र विधिसूत्रैक वाक्यतया लक्ष्य संस्कारक बोधजनकत्वम् इत्युक्तं वर्तते। तर्हि एकवाक्यतायाः स्वरूपं किं वर्तते, कथं च एकवाक्यता भवति तस्मिन् विषयेपि किञ्चित् विचारितं वर्तते। एकवाक्यता च त्रिधा भवति, पदैकवाक्यता, पदार्थैकवाक्यता, वाक्यैकवाक्यता च। स्वघटक पद प्रयोज्य विषयता निरूपित विषयता प्रयोजक पद घटितत्वं पदैकवाक्यत्वम्। एवं रूपेण तत्र पदार्थैकवाक्यत्वस्य लक्षणं वर्तते सोपस्थाप्यार्थनिष्ठ विषयता निरूपित विषयता प्रयोजक पद घटितत्वम्। वाक्यैकवाक्यत्वस्य लक्षणं च उपजीव्योपजीवक भावापन्न बोध प्रयोजकत्वं वाक्यैकवाक्यत्वमेव। अत्र पदैकवाक्यतायाः उदाहरणं मिदेर्गुणः इको गुणवृद्धिः इति वर्तते। अत्र मिदेर्गुणः घटकः तत्र इको गुणवृद्धिः इति घटकः या इक इति पदं वर्तते। तादृश पद प्रयोज्य विषयता प्रयोजक पद घटितत्वम् अत्र भवति। इक पद घटितत्वम् अत्र वर्तते। यतोहि इकः पदम् एव तत्र मिदेर्गुणः इत्यत्र वर्तते। मिद् घटकः यः इक वर्तते, मि घटकः इकारः तस्य गुणः भवति। एवम् अत्र विधिपरिभाषाशास्त्रयोः पदैकवाक्यता भवति। पदार्थैकवाक्यतायाः उदाहरणं भवति तस्मिन् दृष्टे पूर्वस्य। अत्र तस्मिन् दृष्टे पूर्वस्य इत्यत्र अव्यवहितपूर्वत्वं, तत्र सप्तम्यन्तपदाव्यवहितपूर्वत्वम् इत्येव अर्थः। अजव्यवहितपूर्वत्वविशिष्टस्य इकः स्थाने यण् भवति रूपेण अर्थः कश्चन जायते। तो अत्र पदार्थैकवाक्यता जायते इति। एवं तत्र तस्मिन् दृष्टे पूर्वस्य इको गुणवृद्धिः इति विधिपरिभाषाशास्त्रयोः वाक्य तत्र उदाहरणं वर्तते पदार्थैकवाक्यतायाः। एवमेव वाक्यैकवाक्यतायाः तत्र परिभाषा विषये उदाहरणं तादृशं नास्ति, अपितु संज्ञाशास्त्र विधिशास्त्रयोः एव तत्र वाक्यैकवाक्यता भवति। यथा वृद्धिरेचि सूत्रे इति यद् वाक्यं तत्र वृद्धिरादैच् इति सम्पूर्णं वाक्यं तत्र प्रवर्तते। वृद्धिरादैच् इति वाक्यम् उपजीव्यं वर्तते, वृद्धिरेच इति वाक्यम् उपजीवकं वर्तते। तो अत्र उपजीव्योपजीवक भावापन्न बोध प्रयोजकत्वम् अत्र वर्तते। अतः अत्र संज्ञाशास्त्र विधिशास्त्रयोः तत्र स्वरूपं गच्छति। पाणिनीय व्याकरणशास्त्रे परिभाषत्वेन गृहीतानि वाक्यानि विविधानि सन्ति। तेषु कानिचित् पाणिनिपठितानि इको गुणवृद्धि इत्यादीनि, कानिचित् पाणिनिभिन्नाचार्य पठितानि व्याख्यानतो विशेष प्रतिपत्तिर्निसन्देहादलक्षणम् इत्यादीनि सन्ति।
पाणिनि भिन्न व्याडि प्रभृतिभिः आचार्यैः संकलिताः पठिताश्च परिभाषाः स्वतन्त्रवाचनिक्यः सूत्रसिद्धवाचनिक्यः लौकिकन्यायसिद्धाः शास्त्रीयसिद्धाश्च सन्ति। सूत्रसिद्धवाचनिक्य एव परिभाषाः ज्ञापकसिद्धाः अपि कथ्यन्ते। काश्चिच्च परिभाषाः लोकेऽपि प्रसिद्धाः। कश्चन शास्त्रीयः न्यायः तेन सिद्धः अपि लौकिकन्यायसिद्धः शास्त्रीयनिषिद्धः सताः कथ्यन्ते। एतासु परिभाषासु भूयस्याः परिभाषाः महाभाष्ये विचारिताः अनुमोदिताः साक्षात् पठिताश्च सन्ति। काश्चन परिभाषाः महाभाष्ये यद्यपि साक्षात् न विचारिताः सन्ति तथापि तासां बीजं तत्रोदाहरणादिरूपेण उपलभ्यते। एवं भूता अपि परिभाषाः पूर्वाचार्ययुक्ताः लक्ष्योपकारिकाश्च सन्ति। एतासु परिभाषास्वेव विद्यते अकृतव्यूहा पाणिनीयः इति परिभाषा। यद्यपि इयं परिभाषा महाभाष्ये कुत्रापि नोल्लिखिता न च कुत्रापि विचारिता तथापि भाष्यानुमोदिता वर्तते। एतस्य विषये तत्र अग्रे उच्यते। परिभाषेयं वैयाकरणसम्प्रदाये सर्वथा पूर्वं पाणिनिमातुलेन दाक्षायणेन आचार्यव्याडिना संकलिते संरचिते परिभाषासूचनम् इत्याख्ये परिभाषावृत्तिग्रन्थे परिभाषासंग्रहग्रन्थे चोपलभ्यते। एतस्याः परिभाषायाः स्वरूपत्रयम् उपलभ्यते परिभाषाग्रन्थेषु। प्रथमं तु अकृतिव्यूहा पाणिनीयः इत्येव स्वरूपं वर्तते। द्वितीयं स्वरूपम् एतस्याः परिभाषायाः प्रसिद्धमस्ति। अकृतिव्यूहा पाणिनीयः कृतमपि शास्त्रं निवर्तयन्ति इति। तृतीयं स्वरूपं वर्तते अकृतिव्यूहा पाणिनीयः प्रवर्तितमपि शास्त्रं व्यावर्तयन्ति। चतुर्थोऽपि कश्चित् पाठः जैनेन्द्र व्याकरण संबद्ध परिभाषा संग्रहे वर्तते। अकृतवद्व्यूहेन सिद्धि इत्यवरूपेण विद्यते। तत्र द्वितीयः पाठः व्याडिकृत परिभाषा संग्रहे वर्तते। क्षीरदेवकृत बृहत् परिभाषा वृत्तिग्रन्थे शाकटायन कृत परिभाषा संग्रहे च स्वीकृतः। तृतीयश्च पाठः पुरुषोत्तमदेव कृत परिभाषा वृत्तौ प्राप्यते। चतुर्थः यः पाठः स तु जैनेन्द्र व्याकरण संबद्ध यः परिभाषा संग्रह तत्र विद्यते इति उक्तमेव। अन्ये समेऽपि आचार्याः नीलकंठ दीक्षितः हरिभास्करः नागेशभट्टः शेषाद्रिसूरिः एवं भूतः अन्येऽपि तत्र परिभाषा वृत्तिकाराः परिभाषा संग्रहकाराः सर्वेऽपि अकृतव्यूहा पाणिनीयः इत्येव परिभाषायाः स्वरूपं स्वीकुर्वन्ति। अनेन जनेनापि तत्र परिभाषार्थचन्द्रिका इत्याख्यः ग्रन्थः विरचितः। तत्रापि अकृतव्यूहा पाणिनीयः अयमेव पाठः स्वीकृतः वर्तते। यद्यपि एवं रूपेण अस्याः परिभाषाः अनेके पाठाः सन्ति तथापि अकृतव्यूहा पाणिनीयः इत्येव पाठः परिभाषासूचनसंज्ञक परिभाषावृत्तौ आचार्यव्याडि स्वीकृतः सर्वमान्यः साम्प्रतं विद्यते। अर्थात आचार्यव्याडिः तत्र परिभाषायाः स्वरूपद्वयं स्वीकृतवान्। परिभाषासूचने इति ग्रन्थे यत्र परिभाषायाः वृत्तिः अपि तैः विहिता वर्तते तत् अकृतव्यूहा पाणिनीयः इति पाठः वर्तते। किन्तु यत्र यः तेषां तत्र परिभाषा संग्रह एकः ग्रन्थः वर्तते तत्र तादृशः पाठः नास्ति, तद्भिन्नः पाठः वर्तते। यथा पूर्वमेव उक्तं सः पाठः। यासु वृत्तिषु परिभाषा संग्रहितान्ये पाठाः अंगीकृताः ते वस्तुतः फलितार्थकथनाय अथवा स्पष्टप्रतिपत्तये ते वर्तन्ते। विचारदृष्ट्या तत्र तेषां गुरुस्वरूपत्वात् अथवा अल्पस्वरूपत्वात् यथा अत्र अकृतव्यूहेन सिद्धि अकृतवद्व्यूहेन सिद्धिः तत्र जैनेन्द्रकृतः यः पाठः सत्प्रतः स तत्र
अतीव अल्पः अथ च तत्र तादृशं पूर्वं सम्पूर्णं स्वरूपं न कथयति तत्र एतदपि तथा शोभनं नास्ति। अन्ये च पाठाः कृतविवाहपाणिनीयः कृतमपि शास्त्रं वर्तयन्ति अथवा कृतविवाहपाणिनीयः प्रवृत्तमपि शास्त्रं व्यावर्तयन्ति इति पाठः यद्यपि सर्वं स्वरूपं कथयेत् तथापि तत्र गौरवं वर्तते यतो हि अकृतविवाहपाणिनीयः इत्येव पाठे सर्वं सिद्ध्यति। तदर्थ प्राप्तये तत्र भिन्नः पाठः न स्वीकरणीयः। परिभाषेयं ज्ञापक सिद्धा इति मन्यन्ते समेऽपि परिभाषावृत्तिकाराः, किन्तु केन सूत्रांश विशेषेण इयं ज्ञाप्यते इत्यस्मिन् विषये त्रीणि मतानि सन्ति। प्रथमं मतं व्याडेः, स च कथयति अत्र परिभाषा सूचन ग्रन्थे या वृत्तिः वर्तते सा वृत्तिः अस्माभिः अत्र उपस्थाप्यते। व्यूहो नाम रचना, यथा प्राप्तस्य साधनं स्थापना व्यूहो लक्षणा रचना पाणिनीयानाम् आचार्याणाम् अकृतवत् भवति। कार्यं दृष्ट्वा यत् कृतं तत् सर्वं निवर्तते। कथं ज्ञायते यदयम् उर्रित् इत्यत्र उर्रिदिति ब्रवीति। कथं कृत्वा ज्ञापकम् अत्र वृत्त इत्येवादीनां णौ चङ् परे हृदेव भवतीत्युच्यते। तेषां च अवश्यं ऋकारस्य णौ पुगान्तलघूपथगुणवृद्ध्युपधैर्भवितव्यं। तेषु कृतेषु नायं हृद्भवति। युक्तं हि तावद् वक्तुम् इररामृतः इति तद् यतः उर्रित् इत्याह तत् ज्ञापयति गुणवृद्ध्युपधैत्वानि कार्यं दृष्ट्वा निवर्तन्ते तत् हृदेवासौ भवति। किमेतस्याज्ञापने प्रयोजनं? प्रियग्रामणिकुलं यस्य प्रियग्रामणिकः शेषाद् विभाषा इति कपि कृते ह्रस्वत्वं निवर्तते। पश्चात् ह्रस्वे नपुंसकेति ह्रस्वत्वं भवति। अर्थात उर्रित इति सूत्र प्रवृत्ति समये तत्स्थल विशेषे इत्वे गुणे वृद्धौ उपधैत्वे प्राप्तौ सत्यां रीति इति विधान वेलायाम् अनया परिभाषया इत्व गुण वृद्ध्यादयः स्वतो निवर्तन्ते। परिभाषाया अभावे तेषां निवृत्तिर्न स्यात्। अतः सूत्ररिद् ग्रहणेन एषा परिभाषा ज्ञाप्यते। तेन प्रिय ग्रामणिकुलं यस्येति विग्रहे बहुव्रीहि समासे समासान्त कप् प्रत्यये उत्तरपदस्य लोपे सति प्रिय ग्रामणिकः इत्यत्र केणः इति सूत्रेण ह्रस्वो भवति। ह्रस्वो विहितः ह्रस्वः निवर्तते। परिभाषानया पश्चात् ह्रस्वो नपुंसके इत्यनेन ह्रस्वो भवति इति व्याडेराशय। यतो हि कप् प्रत्ययस्य क परे केणः इति सूत्रेण विहितस्य ह्रस्वस्यैव न कप् इत्यनेन निषेधः भवति, न तु नपुंसक ह्रस्वस्य अनेन। अतः नपुंसक ह्रस्वः अत्र भवितुम् अर्हति। आचार्य पुरुषोत्तम देवः एतस्याः ज्ञापकं गोर तद्धित लुक् इति सूत्रे अतद्धित ग्रहणम् अंगीकरोति। तद् यथा लिंगं चास्याः गोर तद्धित लुक् इति अतद्धित ग्रहणं तद्धि शुभ लुक् निषेधो मा भूत्येवर्थं क्रियते राजगवीयति इति। अत्र च पूर्वेव निष्पन्नश्टच् उत्तरकालं क्यच् कृते शुभलिखि यदा वृत्तोपि टच् निवर्तते तदैतदर्थवद् भवति। शीरदेवश्च समर्थानां प्रथमाद्वा इत्यत्र समर्थ ग्रहणं गोरत्तद्धिलि तद्धित ग्रहणं च परिभाषा ज्ञापकं मन्यते। एवमेव लीलकंठ दीक्षितोपि मन्यते। समर्थानां प्रथमाद्वा इति सूत्रभाष्ये किं पुनः समर्थम अर्थाविधाने यत् समर्थम किं पुनस्तत् कृतवर्णानुपूर्वीकं पदं सौत्थितिः वैक्षमाणिः इत्यत्र सौत्थिति प्रयोगे तत्र किं पुनस्तत् कृतवर्णानुपूर्वीकं पदं सौस्थितिः वैक्षमाणिः एवं रूपेण भाष्यम्। तत्र सौस्थितिः इति प्रयोगे कैयटः कथयति विभाज्यान्व्याख्याने सु उत्थित इत्यस्मादपि प्रत्ययः स्यात् ततश्च सा उत्थितिरित्यनिष्ठ प्रसंगः वारणादांगं बलीयः इति वृद्धि प्रसंगः।
नन्वन्तरङ्गात् वारणेषु कार्येषु कृतेषु प्रत्ययो भविष्यति। एवं तर्हि तदनेन समर्थवचनेन ज्ञाप्यते अस्ति इयं परिभाषा अकृतविवाह पाणिनीया इति। तेन पपुषः तस्थुतः इत्यादि सिद्धं भवति। अत्रान्तरङ्गत्वात् पूर्वं कृतेऽपि इडागमः एतत् परिभाषा वशान् निवर्तते। एवं रूपेण तत्र कैयटः व्याख्यानमाह। अनेन ग्रन्थेन प्रतीते यत् कैयटः केवलं समर्थ ग्रहणमेव परिभाषा ज्ञापकं मन्यते। गोरतद्धिति तत्र अतद्धित ग्रहणम्। एवमेव तत्र पुर्रित् इत्यत्र ऋत् ग्रहणस्य तत्र एतस्य ज्ञापकं नैव मन्यते। तथैव कैयटः पश्चाद्वर्तिनः आचार्याः भट्टोजीदीक्षिताः नागेशाः सर्वेपि तथैव तेषाम् अन्वयनं स्वीकुर्वन्ति। अर्थात् सर्वेपि समर्थग्रहणेनैव एतां परिभाषां तत्र ज्ञापयन्ति। अत्रोच्यते अकृतविवाह पाणिनीयेति परिभाषा ज्ञापकानि समर्थानां प्रथमाद्वा इत्यत्र समर्थग्रहणं, गोरतद्धित् इत्यत्र अतद्धितग्रहणं, उरित् इत्यत्र हृद्ग्रहणं त्रीणि सन्ति। उरिति हृद्ग्रहणस्य ज्ञापकं केवलं ब्याडिर्मन्यते। पुरुषोत्तम देवः गोरतद्धित् इत्यत्र अतद्धितग्रहणं ज्ञापकम् अङ्गीकरोति। क्षीरदेव नीलकंठ दीक्षितौ समर्थग्रहणम् अतद्धितग्रहणम् इत्युभयं ज्ञापकं मन्येते। अन्ये च कैयट दीक्षित नागेश प्रभृतयः केवलं समर्थग्रहणे परिभाषका ज्ञापकं मन्यन्ते। ज्ञापकं च लक्ष्यानुसारेण सामान्यापेक्षं विशेषापेक्षं च अंगीक्रियते। एतेषु प्रथमं सूत्रं वर्तते समर्थानां प्रथमाद्वा। इदं सूत्रं चतुर्थाध्यायस्य प्रथमपादस्य 82तमं सूत्रं वर्तते। अत्र समर्थग्रहणेन च इयं परिभाषा ज्ञाप्यते। तत्र सामान्यापेक्ष ज्ञापक स्वीकारात् तत्र उर्रित् इति सूत्रे गोरतद्धित् इति सूत्रेपि परिभाषानया लक्ष्यसिद्धे सत्वात् तत्र पश्चात् वर्तिसूत्रद्वये अर्थात् उर्रित् इति सूत्रे गोरतद्धित् इति सूत्रे पृथक्तया परिभाषायाः ज्ञापनं तर्कसङ्गतं नास्ति इति कृत्वा समर्थानां प्रथमात्मा इति सूत्रेण समर्थग्रहणेनैव एषा परिभाषा ज्ञापनीया इति वक्तुं शक्यते। तो सूत्रद्वयं तत्तत्पदमत्रैव तात्पर्यग्राहकम् अङ्गीकरणीयं। किञ्च समर्थानाम् इति सूत्रं विहाय तद्भिन्न सूत्रद्वये भाष्यग्रन्थोऽपि नोपलभ्यते। भाष्यकारः तत्र किं वक्ति इत्यपि तस्य ज्ञानं नास्ति इति कृत्वा समर्थानां प्रथमाद्वा इति इत्यत्र भाष्यस्य सत्वात् कैयटस्य तथा विचारात् तथा कल्पनं तत्र उचितं वर्तते। सर्वत्र लाघवश्चादरात् कैयटाभिमतमेव अत्र उचितं प्रतीयते। अकृतविवाह पाणिनीयेति परिभाषा विचारश्चेत्थं तत्र नागेशभट्टेनापि कृतं, तस्य व्याख्यानं तथैव भूतिकारेणापि कृतं वर्तते। विशिष्टः ऊहः व्यूहः न कृतः व्यूहः विशिष्टनिश्चयैस्ते अकृतव्यूहाः पाणिनिशास्त्रे ध्यातारो भवन्ति। अत्र भाविनिमित्तविनाश इत्यस्य अध्याहारः क्रियते। तेन निमित्तविनाशे संभाविते सति पाणिनिशास्त्राध्येतारः शास्त्रप्रवृत्तिविषयकविशिष्टनिश्चयं न कुर्वन्ति इति परिभाषार्थः सम्पद्यते। यतो हि अत्र प्रसंगः बहिरंगान्तरंगनिमित्तानां वर्तते। अतो बहिरंगशास्त्रेण अंतरंगशास्त्रनिमित्तविनाशे संभाविते सति पाणिनिशास्त्राध्येतारः अंतरंगशास्त्रप्रवृत्तिविषयकविशिष्टनिश्चयं न कुर्वन्ति इति परिभाषायाः निष्कृष्टार्थः स्वीकरणीयः। अकृतविवाह पाणिनीय इति परिभाषायाः ज्ञापकं कैयट मतेन समर्थानां प्रथमाद्वा इति सूत्रे समर्थग्रहणं विद्यते इति पूर्वमुक्तमेव। समर्थपदमत्र कृतसन्धिकार्यपरम् इत्यपि विचारः सञ्जातः। तो कृतसन्धिकार्यात् प्रातिपदिकात् तद्धित प्रत्ययः यथा स्युः तदर्थं सूत्रे समर्थग्रहणं विद्यते। महाभाष्ये तावत् समर्थपदस्य कृतवर्णानुपूर्वीकम् इत्यर्थो विहितः वर्तते।
तच्च परिनिष्ठित पदबोधकं वर्तते। परिनिष्ठितत्वं चात्र कृतिसन्धिकार्यत्वम् अस्ति। एवं फलतः कैयटमते यत् समर्थपदस्य कृतसन्धिकार्यमित्यर्थः वर्तते तदेव सिद्ध्यते। तस्य सुत्थितपदे वीक्षमाणपदे एव वर्तते, न तु सु इत्थित वीक्षमाण इत्यादो वर्तते। समर्थग्रहण सामर्थ्यात् सुत्थित शब्दात् वीक्षमाण शब्दात् च अतः सूत्रेण इय प्रत्यय सति तत्र आदिवृद्धौ सत्यां तत्र सौत्थितिः वैक्षमाणिः इत्युदाहरणानां सिद्धिः भवति। अत्र समर्थपदाभावे सु इत्थित वीक्षमाण इत्यवस्थायाम् इय प्रत्यये आदिवृद्धौ क्रमशः आवादेशे आयादेशे च कृते सति सा उत्थितिः वाईक्षमाणिः इति अनिष्टप्रयोगौ स्याताम्। समर्थग्रहणेन तु कृते कृतसन्धिकार्या सुत्थित शब्दात् वीक्षमाण शब्दात् च ई प्रत्यये सति सौत्थितिः वैक्षमाणिः इति प्रयोगो सिद्ध्यतः। किन्तु असिद्धं बहिरंगम अंतरंगे इति परिभाषा बलात् सु इत्थित इति वीक्षमाण इति प्रयोगद्वयावस्थायां सवर्ण दीर्घस्य इय प्रत्ययस्य प्राप्तिवेलायां नित्यत्वात् अंतरंगत्वात् च पूर्वं दीर्घे पश्चात् इय प्रत्यये आदिवृद्धौ सत्यां स्वादिकारे च कृते सति तत्र सौत्थितिः वैक्षमाणिः इति प्रयोगो सिद्ध्यतः। समर्थग्रहणं विनापि तच्च समर्थं ग्रहणं व्यर्थं सत् इमां परिभाषां ज्ञापयति। परिभाषाम् अस्यां सत्यां तद्व्यवस्थया ई प्रत्यये सति इत्वाद् आदिवृद्ध्या अंतरंगस्य अकः सवर्णे दीर्घः इत्यस्य सवर्णाच् रूप निमित्त विनाश संभावनायाः सत्वात् तस्या प्रवृत्तौ सत्यां पूर्वं सु उत्थित इत्यवस्थायां ये प्रत्यय आदिवृद्धौ कृतायां सत्यां साबुत्थिति निष्ठ प्रयोगः सिद्धेत् तद्वारणाय सूत्रे समर्थग्रहणं चरितार्थं भवति। समर्थग्रहणे सति कृतिसन्धिकार्या सूति शब्दात् ये प्रत्यय आदिवृद्धौ सत्यां सौत्थितिः वैक्षमाणिः इति प्रयोगौ सिद्ध्यतः। चेदुच्यते दीर्घरूप एकादेश प्रवृत्ति समये वृद्ध्या प्राप्त्या दीर्घे कृते तेनैव निमित्त विनाशस्य सत्वात् वृद्धेः प्राप्तावपि न तया तन्निमित्त विनाशः चेत् तन्नोचितं वृद्ध्यैव सवर्ण दीर्घ निमित्त विनाशस्य सत्वात्। अर्थात् बहिरंगेण अंतरंग शास्त्र निमित्त विशिष्ट विनाशे अस्याः प्रवृत्तिर्भवति इति स्वीक्रियते। वैशिष्ट्यञ्च स्वप्रतियोगिकत्व स्वस्थानिकादेश प्रयोगिकत्व एतदन्यतर संबंधः। प्रथम संबंधः सेदृशः इत्यादौ वर्तते, द्वितीयश्च सौत्थितिरित्यत्र इति न दोषः भवति। चेदुच्यते अंतरंग दीर्घ दृष्ट्या बहिरंग वृद्धेः सिद्धत्वात् दीर्घे कृते सति पश्चात् वृद्धौ सत्यां प्रयोग सिद्धेः समर्थग्रहणं व्यर्थमेव तदपि न समीचीनम्। समर्थग्रहण अकृत व्यूहा पणनीया इति परिभाषा ज्ञापनेन सह इत्यपि ज्ञाप्यते। एतदस्याः विषये असिद्धं बहिरंगमन्तरम् इति परिभाषा न प्रवर्तते। अपि च समर्थग्रहणेन अंतरंग परिभाषा अनित्यत्वमपि न ज्ञापयितुं शक्यते। अंतरंग परिभाषायाः समकाल प्राप्त बहिरंगस्य पूर्वं जात बहिरंगस्य च अंतरंग शास्त्रेण कार्ये कर्तव्य असिद्धत्वं बोधनाय प्रवृत्तेः न तु जाते अंतरंग कार्य बहिरंग शास्त्र असिद्धत्वं तया बोध्यते प्रमाणाभावात् फलाभावाच्च। अतः सुत्थितादौ एकादेशस्य परिभाषा साध्यत्वाभावात् अंतरंग परिभाषायाः अनित्यत्व ज्ञापनं न संभवम्। किंच अकृतव्यूहा पाणिनीय इति परिभाषा स्वीकारे तयैव लक्ष्य सिद्धेः अंतरंगानपि विधीन् बहिरंगो लुग् बाधते अंतरंगानपि विधीन् बहिरंगो ल्यब् बाधते इति परिभाषा द्वयस्यापि आवश्यकता न भवति इत्यतिरिक्त लाघवोऽपि भवति एतस्याः परिभाषायाः स्वीकारे। यतो हि गोमद्दण्डी इत्यत्र गोमाञ्चासौ दण्डी च इति लौकिक विग्रहे सति गोमत्सु दण्डिनसु
इत्यलौकिक विग्रहवाक्ये हलङ्ग्याभ्यो दीर्घा श्रुतिः स्पृक्तं हले इति सूत्र निमित्तस्य सु इत्यस्य सुपो धातु प्रातिपदिक इत्यनेन विनाश संभावनया अकृतव्यूह परिभाषया हलङ्ग्यावो इति सूत्रस्य प्रवृत्तिरेव न भवति। तो सूत्रात् प्रवृत्तेः सत्वात् पूर्वोक्त प्रयोग सिद्धये प्रथमा परिभाषा नावश्यकी भवति। एवमेव प्रपूर्वक धा धातोः त्वा प्रत्यये अंतरंग शास्त्रस्य दधातेर्हि इत्यस्य निमित्त सत्वा प्रत्ययस्य ल्यब् विधानेन निमित्त विनाश संभावनाया सत्वेन ही विधायक शास्त्रस्य अकृत व्यूह परिभाषाया व्यवस्थया अवृत्तेः द्वितीयापि परिभाषा तदर्थं नावश्यकी भवति। चेदुच्यते अकृत व्यूह पाणिनीय इति परिभाषा स्वीकारे अल्लोपो न इत्यत्र तपरकरणं व्यर्थं भविष्यति। यतो हि अत्र अनप्राणने धातोः अनिति श्वसिति इति विग्रहे क्विप्रत्यये सर्वापहारलोपे अनुनास किज्झलोः किङ्गिति इत्यनेन उपधा दीर्घे आन इत्यवस्थायां द्वितीया बहुवचने शस् प्रत्यये आन अस इत्यत्र भसंज्ञायां सत्याम् अल्लोपो नः इत्यत्र तपरकरणाभावे आकार लोपः तेन स्यात् तद्वारणाय तत्र तपरकरणं विद्यते। अकृतव्यूह परिभाषया तेन सूत्रेण आकार लोप संभावनायां दीर्घस्य अप्रवृत्तेः तद्वारणाय तत्र तपरकरणं व्यर्थमेव स्यात्। तेन ज्ञायते परिभाषेयं नास्ति तदपि न समीचीनम्। यतो हि तपरकरणेन तत्र अकृतव्यूह परिभाषा अनित्यत्वज्ञापनेन तपरकरणस्य तत्र चरितार्था भवति। अपि च समर्थग्रहणेन अस्याः ज्ञापनात् पपुषः तस्थुषः इत्यादि भाष्य प्रयोगाणापि सिद्धिर्भवति। यतो हि पाधातोः क्वसु प्रत्यय अनुबन्धलोपे द्वितीय अभ्यासादिकार्ये कृते सति प्रथमैकवचने पपिवान् इति रूपं जायते एवं स्था धातोः तस्थिवान् इति रूपं जायते। तत्रैव शस् प्रत्यये इडागम निमित्तस्य बलादित्वस्य वसो संप्रसारणमिति संप्रसारण विधानेन विनाश संभावनाया सत्वात् वश्वेत्काजात् घसाम इत्यस्य इति विहितस्य इडागमस्य अप्रवृत्तेः संप्रसारणस्यति आकारलोपे पपुषः तस्थुतः इत्यस्य सिद्धिर्भवति। नागेशभट्टश्चात्र परिभाषा विचार समये इमां लोकन्याय सिद्ध इत्युक्तवान्। किन्तु तत्र यौ न्यायोदाहरण विशेषौ प्रदर्शितौ तौ शास्त्रीयौ एव वर्तेते। तथापि निमित्त विषयणी या चर्चा सा लोके शास्त्रे उभयत्रापि अस्ति। तेनेयं लोकन्याय सिद्धा इत्येव वक्तुं शक्या। तथा ही लोके निमित्तं द्विविधं दृश्यते। कार्यस्थितौ नियामकं तत् अनियामकं च। प्रथम यथा अयमेकः इति इमौ द्वौ इत्यपेक्षा बुद्धिः द्वित्वादि संख्या नियामिका भवति। तस्याः अपेक्षा बुद्धेरभावे द्वित्वादि संख्या न भवन्ति। एवमेव वेदांत शास्त्रे प्रारब्ध कर्माणि यानि तत्र कथितानि तानि संसार स्थिति नियामकानि जीवस्य प्रसिद्धानि। तेषाम् अभावे संसारः भावः भवति जीवस्य। यतो हि कर्माणि त्रिविधानि वर्तन्ते क्रियमाणानि संचितानि प्रारब्धानि च। येषां फलभोगः प्रारभते तानि प्रारब्धकर्माणि। अस्माकं तच्छरीर प्राप्तिरपि प्रारब्धकर्म फलं वर्तते। तेषां क्षीणे सति संसारस्य अभावः जायते। एवञ्च संसारस्थितिकारकाणि प्रारब्धकर्माणि मन्यन्ते। द्वितीयं च निमित्तं कार्यस्थिति अनियामकं यथा घटादौ दण्डादि। यद्यपि दण्डः घट निर्माणे कारणं भवति किन्तु दण्डनाशे घटनाशः न भवति। एवं तत्र दण्डनाशेऽपि घटानाशस्य तत्र अदर्शनात्। शास्त्रे च लक्ष्यानुसार व्यवस्था। यथा सेदुषित्यत्र सेदिवस अश इत्यादौ
संप्रसारणेन बलादिरूप निमित्तस्य विनाश संभावनायां तन्निमित्तकस्य इडागमस्यापि निमित्तिर्भवति। पट्टि इत्यादौ पट्व्या इत्यादौ पटु इ अ इत्यत्र उकारस्य यणः निमित्तस्य ईकारस्य आकारे परे यथा नाश संभवेपि उकारस्थानिकस्य यणः निवृत्तिर्न भवति इत्येवं परिभाषा विषये प्रतिपादयति नागेशः। परिभाषा अस्याः विषये नागेशः कथयति परेतु इत्यादिना यत् सेद वस अस इत्यलौकिक विग्रहवाक्ये इट संप्रसारणयोः प्राप्तौ प्रतिविधित्वात् वसो संप्रसारणे प्रतिपद विधित्वात् वसो संप्रसारणम् इत्यनेन संप्रसारणे सति बलादित्वाभावात् इडगामाभावे सेदृशः इत्यादि प्रयोगाः इमां परिभाषां विनापि सिद्ध्यन्ति। यद्यपि प्रतिपद विधित्वम् अनवकाशत्वे सत्ये बाधकत्वे हेतुः तथापि सावकाशत्वेपि प्रतिपद विधित्वस्य पूर्ववृत्तो नियामकत्व स्वीकारे परिभाषां विनापि प्रयोग सिद्धिर्भवत्येव। अतएव असिद्धवदत्राभात् इति सूत्रभाष्ये कैयटोपि पपुषः पश्य इति प्रयोग सिद्धये निमित्तापाय नैमित्तिकस्याप्यपायः इति परिभाषायाः भाष्ये अनाश्रयणात् इति कथेन अकृत व्यूह परिभाषां विनापि परत्वात् नित्यत्वात् च इटं बाधित्वा संप्रसारणे सति अथवा संप्रसारणं तदाश्रयं च कार्यं बलवद्भवति इति न्यायेन पूर्वं संप्रसारणे सति पपुषः पश्य इत्यादि प्रयोगाः सिद्ध्यन्ति। समर्थानामिति सूत्रे समर्थग्रहणं च न्यायसिद्धार्थानुवादाय अनुवादाय एव इति बोध्यं। विषुणः इत्यादौ अकृत संदेह प्रत्यय दर्शनेन सर्वत्र तथा भ्रमवारणाय किंच सुउत्थितः अस इत्यवस्थायां वारणादांगं बलीयः इति परिभाषया वर्णकार्यं सवर्णदीर्घं प्रवाद्य अंगकार्यस्य आदि वृद्धेः प्राप्तौ तद्वारणे समर्थानि समर्थग्रहणं सफलम् अपि अस्ति। अतएव असिद्धवत्राभात् इस सूत्रभाष्ये कात्यायनस्य वसु संप्रसारणमद्विधौ सिद्धं वक्तव्यम् इति वार्तिकमपि पौष इत्यादि सिद्धये चरितार्थं भवति। तत्र च भाष्यकारः पपा वस अस इत्यत्र वार्तिकबलात् तत्र वसोः संप्रसारणे कृते आतो लोपे यथा सात् इति कथितवान्। एतद् वार्तिकाभावेति पूर्वम् इति सति तस्मिन् परे तन्निमित्त आतो लोपः स्यात् तद भाष्यकथनम् असङ्गतं स्यात्। परिभाषा स्वीकारेति उक्त कात्यायन वाक्यं विना प्रयोग सिद्धौ वार्तिकं तद्भाष्यं च व्यर्थं स्यात्। किंच अकृत व्यूह परिभाषा स्वीकारे भाष्य स्वीकृतयोः अंतरंगाना विधिन बहिरंगो बाध्यते अंतरांगण विधिन बहिरंगो बाधते इति परिभाषयोरपि व्यर्थता स्यात्। अकृत व्यूह परिभाषा च महाभाष्ये न क्वापि समाश्रिता तां विनापि लक्ष्य सिद्धेः सत्वात्। यद्यपि पद संस्कार पक्षे हरिर्हरति हरिर्गच्छति इति प्रयोगाः न सिद्धेयुः परिभाषा अस्याः अस्वीकारे तथापि तस्मिन् पक्षे हरिहरति ते प्रयोग स्वीकारे न कापि हानि। एक तत्र पक्षेण लक्ष्य सिद्धौ पक्षांतरेण दोषदानस्य अनुचितत्वात् हरिर्हरित्यादि प्रयोगाः वाक्य संस्कार पक्षस्य आश्रणीया एवं रूपेण नागेश भट्टः सम्यक् रीत्या सतर्कम् इमां परिभाषां तत्र अस्वीकृतवान्। अत्रुच्यते सेदुषः इत्यत्र सेदवस अस इत्यवस्थायां वसोः संप्रसारणम् इत्यनेन प्रतिपद विधित्वात् संप्रसारणस्य यथा प्राप्तिः वर्तते तथैव प्रतिपद विधित्वेनैव वस्वे काजात् घसाम् इत्यनेन बलादित्वात् इडागमस्य प्राप्तिर्वर्तते। वसोः संप्रसारणम् इति सूत्रं च विदुषः इत्यत्र चरितार्थम्। अतस्तस्य प्रतिपद विधित्व बलं मंदं भवति। कृतद्विर्वचनानाम् एकाचाम् आदन्तानां घसेश्च वसोः इड विधायकं च वश्वेच कादात् घसाम इति सूत्रम् अनवकाशत्वात् प्रतिपद विधित्वात् च पूर्वमेव प्रवर्तेत। तेन पूर्वम् इडागमे सति पश्चात् संप्रसारणे कृतेपि इटः श्रवणापत्तिः स्यात्। अतस्तद्वारणाय परिभाषेयम् आवश्यकी वर्तते। तस्याः परिभाषाः ज्ञापनाय च समर्थानाम् इति सूत्रे
समर्थग्रहणमपि आवश्यकं भवति। ज्ञापिता चायम् अकृतयोः परिभाषायां सौत्थतिः वैक्षमाणि इत्यादीनामपि सिद्धिर्भवति। असिद्धवदत्राभावात् इति सूत्रे वसु संप्रसारणमद्विधौ सिद्धं वक्तव्यम् इति वार्तिकं तत्रत्यो भाष्यग्रन्थोऽपि न व्यर्थो भवति। यतो हि अनया परिभाषया इडागम संप्रसारणयोः प्राप्तयोः वलादिरूपेडागम निमित्त विनाश संभावनायाम् इडागमस्य निवृत्तेः अप्रवृत्तेर्वा सत्वात् संप्रसारणे सति उस निमित्तक एव आतो लोपः प्राप्नोति पौरुषः इत्यत्र न तु इड निमित्तकः। अतो न वार्तिक विरोधः अपि च चौ प्रत्यंगस्य प्रतिषेधः इति वार्तिकं वार्तिकृता आरब्धं न च भाष्यकृता प्रत्याख्यातं। प्रत्यंगम अर्थात अंतरंगम अस्याः परिभाषायाः सत्वात् तद्वार्तिकस्य तत्रत भाष्यग्रन्थस्य च व्यर्थता स्यात् इत्यपि नागेशकथनं दोषयुक्तमेव। यतो हि उक्तभाष्यं कस्यचित् अन्यस्य मतेन वर्तते। चौ इत्यत्रं च भाष्यम् एवं रूपमस्ति। इहान्ये आचार्याः चौ प्रत्यंगस्य प्रतिषेधमाहुः तद् इहापि साध्यं नैष दोषः एतदेव ज्ञापयति आचार्यः न चौ प्रत्यंगं भवति इति। यदयं चौ दीर्घत्वं शास्ति प्रत्यंगं नाम वर्णाश्रयो विधिर्यणादेशो आकाशवर्णे दीर्घत्वं च एवं रूपः भाष्यग्रन्थः अत्र वर्तते। अस्य भाष्यग्रन्थस्य अकृतव्यूह परिभाषया सह न विरोधः। भाष्यस्थेन ज्ञापयति इति पदेन आंशिकैतत्परिभाषार्थ ज्ञापनस्यैव सत्त्वेन तत्सिद्धिः। अन्यथा दीर्घविधान सामर्थ्यात् ज्ञाप्यति इति भाष्यग्रन्थः ज्ञाप्यति इति स्थाने स्यात्। छोषूडनासिके इति सूत्रे प्रष्टा प्रष्टुम इत्यादि प्रयोगेषु तुक श्रवणं न स्यात्। एतदर्थं भाष्यकारः निवृत्तेऽपि वै किंचित् ग्रहणे अवश्यमत्र तुकभावार्थो यत्नः कर्तव्यः। अंतरंगत्वाद्धि तुक प्राप्नोति छोरिति तुकासह सन्निपात ग्रहणं विज्ञायते इत्याह। अकृत व्यूह परिभाषा स्वीकारे अयं भाष्यग्रन्थोऽपि व्याकुप्येति। यतो हि लुङ् निमित्तस्य छकारस्य विनाश संभावनाया तुको अप्रवृत्तेः अवश्यम इत्यादि भाष्य कथनम असंगतं स्यात् इत्यपि नागेश कथनम नोचितम्। कथम अल्लोपोनः इत्यत्र तपरकरणेन अकृतव्यूह परिभाषायाः अनित्यत्व ज्ञापनात् सूत्रेऽस्मिन् तस्या अप्रवृत्ते नात्र भाष्या संगतिः अपि च आवश्यकमत्र यत्नः कर्तव्य इति भाष्यग्रन्थस्य संगतिश्च प्रकृति प्रत्यापत्ति वचनादिना अकृतव्यूह परिभाषाया अनित्यत्वेन तुको निवृत्ते यत्नो अवश्यं कर्तव्यः इति व्याख्यानेनापि भवति। किंच वाचि धातोः वाञ्छति इति विग्रहे क्विप् प्रत्यये सति तत्र शादेश विधानाय छोषूडनुनासिके इति सूत्रे सतुक निर्देशस्य आवश्यकता त्र सिद्ध्यत्येव। अतः परिभाषा स्वीकारे न कापि हानि। किंच अंतरंगानपि विधीन बहिरंगो लुग् बाधते अंतरंगानपि विधीन बहिरंगो ल्य बाधते इति परिभाषा द्वयमपि अकृतव्यूह परिभाषा फलितार्थत्वेन स्वीक्रियते चेत् तदा प्रत्ययोर्पदयोश्च अपो जग्धिर्ल्यप्ति किति इति इत्यनयोश्चारितार्थेन तज्ज्ञापक वसात् लुग्ल्यपो अंतरंग बाधकता भाष्योक्ता भज्येत इति नागेश कथनस्य स्वयमेव समाधानं भवति। यद्यपि परिभाषेयं महाभाष्ये साक्षात् निर्दिष्टा नास्ति तथापि समर्थानामिति सूत्रे पपुषः पश्य से दुषः इत्यादि प्रयोग सिद्धे सा च आवश्यकी। किंच घटश्च सेदिवाञ्च अनयोः घट सेदिशोः इति प्रयोग सिद्धे परिभाषेयम् आवश्यकी वर्तते। यतो हि घट सदवस् इत्यवस्थायां समासात् पूर्वमेव अंतरंगता द्वितीय अभ्यासादि कार्ये सति इडागमे ओस इति विभक्तौ संप्रसारणे सत्यपि इटश्रवणापत्तिः स्यात्। अपि च एतस्य अभावे कच्छपि व्याघ्रि इत्यादौ प्रयोगौ तत्र गतिकारको पदानाम् इति परिभाषावतरणस्थौ न सिद्ध्यतः।
यतो हि अंतरंगानापि इति परिभाषया शप प्रत्ययन लुकस्थानीभूत सुप प्रत्यय निमित्तकत्वा भावेपि पूर्वं समास लुकोः कृतयोः अभवातत्वेन गीषा टापो बाध सिद्धे अवतरणा संगति स्यादेव। किंच हरिर्गच्छति इत्यादि प्रयोगाणां पद संस्कार पक्षेपि सिद्धे परिभाषैषा स्वीकरणीया। किंच नागेश भट्टम तदनुयायिनश्च विहाय समेपि परिभाषासु वृत्तिकाराः व्याडिपुरुषोत्तम शीरदेव प्रभृतयः आचार्याः एतत्सर्वं स्वीकुर्वन्ति। भूतिकारः तत्र इमां परिभाषां स्वीकृत्य नागेशभट्टस्य मतं तत्र खण्डितवान्। तत्र भूतिकारः कथयति वस्तुतस्तु अन्तरङ्गानपीत्याद्यनेकवचनकल्पनापेक्षया अनुगतैतत्परिभाषारूप वचनकल्पनमेव युक्तम् एवं रूपेण तत्र पूर्वं प्रतिजानाति अनन्तरं तत्र सम्यक्तया प्रतिपादयति। अते वैभाजित्रमिति सिद्ध्यति। अन्यथान्तरङ्गत्वात् णेर्गुणायादेशयोर्विभाजयितुः लीलोपश्चाय च वक्तव्यः इत्यनेन अन्त्यस्य यकारमात्रस्य लोपापत्तेः मम तु अकृतेति परिभाषया गुणायादेशा प्राप्ता णीरूपेकारलोपेन इष्टसिद्धिः। एवं रूपेण तत्र भूतिकारोऽपि सम्यक्तया अकृतविह परिभाषां तत्र स्वीकृतवान्। एवं तत्र वैयाकरणनिकाय लाघवस्य स्वीकारात् अस्याः स्वीकारे अंतरंगानपि विधीन् बहिरंगो लुग बाधते तत्र एषा परिभाषा अंतरंगानपि विधीन् बहिरंगो व्याधते एषा परिभाषा तत्र स्वीकरणीया न भवति। यद्यपि अनयोः परिभाषयोः स्वीकार्य स्पष्टप्रतिपत्तये तेषामपि तत्र तयोरपि स्वीकारे न कश्चन दोषः इति वक्तुं शक्यते। एवमेव अन्येपि ये टीकाकाराः ते सम्यक्तया इमां परिभाषां स्वीकुर्वन्ति। तत्र यथा तत्र दुर्गा टीकाकारः सोपि तत्र इमां परिभाषां स्वीकरोति। एवमेव तत्र विजया टीकाकारः तत्र जयदेव मिश्रेण या विहिता वर्तते ते कथयन्ति तथा सत्यन्तरङ्गानपीति परिभाषाद्वयेन अनेकत्र क्लिष्टकल्पनं च नाश्रणीयं तत्र इति लाघवम् अस्तु परिभाषा। अर्थात इयं परिभाषा स्वीकरणीयैव। तेपि तत्र नागेशभट्टमतं तत्र खण्डयित्वा इत्थं तत्र विचारं कृतवन्तः सन्ति। एवमेव हैमवती टीका या वर्तते तत्रापि अयमेव विचारः प्रकटितः वर्तते। वस्तुतः सपादसप्ताध्यायी स्थेति स्वीकृत्य औजिढत् इत्यादि सिद्ध्यर्थं त्रैपादिक कार्य प्रतिबंधिकेत्यपि तत्र निवेशनीयमिति गौरवं। तस्मात् येन प्रमाणेन भवतां सपादसप्ताध्यायीस्थ कार्येति वचनस्य स्वीकारः तेनैव अकृतेत्यस्य स्वीकारे लाघवम् इति तत्त्वम् एवं रूपेण तेपि स्वीकुर्वन्ति। इत्थं दृश्यते येपि तत्र गुणैकपक्षपातिनः आचार्याः सन्ति ते सर्वेपि इमां परिभाषां स्वीकुर्वन्त्येव। भूतिकारस्तु एतस्मिन् विषये सम्यक्तया यथा प्रदत्तं तथा अस्माभिः तत्र संक्षेपेण सूचितमेव। भूतिकारः यथा तत्र ग्रन्थस्य पंक्तेः यथा तत्र विचारं विदधाति तथैव नूतनमपि विचारं प्रयच्छति। भूतिकारस्य किमपि वैलक्षण्यं वर्तते। अयं तत्र उपक्रमः विदुषां स्मृतौ यः वर्तते येन अयं प्रकल्पः प्रकल्पितः वर्तते स्थापितः वर्तते ते सर्वेपि अनेन जनेन तत्र धन्यवादत्वेन ज्ञाप्यन्ते।
सर्वेभ्यो नमः इत्येव उक्त्वा सर्वान् प्रणम्य विरमामि। जयतु संस्कृतं, जयतु भारतम्, एवं जयन्तु सर्वे आचार्याः।